हरिः ओम्। श्रीषष्ठी स्तोत्रम्। श्रीप्रियव्रत उवाच। नमो देव्यै महादेव्यै सिद्ध्यै सान्त्यै नमो नमः। शुभायै देवसेनायै षष्ठी देव्यै नमो नमः। षष्ठी देव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठी देव्यै नमो नमः। षष्ठी देव्यै नमो नमः। शक्तेः षष्ठांशरूपाय सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठी देव्यै नमो नमः। षष्ठी देव्यै नमो नमः। पारायै पारदायै च षष्ठी देव्यै नमो नमः। सारायै शारदायै च पारायै सर्वकर्मणां पारायै सर्वकर्मणां। बालाधिष्ठात्री देव्यै च षष्ठी देव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदायै च कर्मणां फलदायै च कर्मणां। प्रत्यक्षायै च भक्तानां षष्ठी देव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु सर्वेषां सर्वकर्मसु। देवरक्षणकारिण्यै षष्ठी देव्यै नमो नमः। शुद्धसत्त्वस्वरूपाय वन्दितायै नृणां सदा वन्दितायै नृणां सदा। हिंसाक्रोधवर्जितायै षष्ठी देव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी पुत्रं देहि सुरेश्वरी। धर्मं देहि यशो देहि षष्ठी देव्यै नमो नमः। भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते देहि विद्यां सुपूजिते। कल्याणं च जयं देहि षष्ठी देव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः। यशस्विनं च राजेन्द्राः षष्ठी देवी प्रसादतः षष्ठी देवी प्रसादतः। षष्ठी स्तोत्रमिदं ब्रह्मन् यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं वरं शुचिर्जीविनं। वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते महावन्द्या प्रसूयते। वीरपुत्रं च गुणिनं विन्द्यावन्तं यशस्विनं सुचिरायुष्मन्तमेव षष्ठी मातृप्रसादतः षष्ठी मातृप्रसादतः। काकवन्ध्या च या नारी मृतापत्या च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठी देवी प्रसादतः षष्ठी देवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठी देवी प्रसादतः षष्ठी देवी प्रसादतः। अथ श्रीसत्यकामः श्रीब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे प्रियव्रतव्रतं षष्ठी स्तोत्रम्।